सर्वेषाम् अभिनन्दनम् अस्मिन् अवसरे। अधुना कविता पठामि। मम विद्यालय मम कृते आशीर्वादः अस्ति। विद्यालयः मम मन्दिरम् अस्ति। विद्यालय मम कृते आशीर्वादः अस्ति। शिक्षकाः अस्माकं सहायकाः सन्ति। सर्वदा ते कर्मतत्पराः भवन्ति। सदा वयं तां सम्मानं कुर्मः। सफलं जीवनं सदा आप्नुमः। एषः विद्यालयः अस्ति मम विद्यालयः। जीवनं निर्माणं करोति एषः मम विद्यालयः। ज्ञानं ददाति आमोदं ददाति। अयं मे विद्यालयः पूर्णाङ्गं कर्तुं प्रयासं करोति। एषः मे विद्यालयः। धन्यवादः। मम नाम स्मिता मलिक अस्ति। अहम् इदानीं संस्कृतस्य कवितां पठामि। मम विद्यालय अतीव सुन्दरं विशालयुक्तम्। अस्माकं शिक्षिका एतवत्र सन्ति। ते अस्माभ्यं महोपदेशं यच्छन्ति। मम विद्यालयस्य लेखना सरला। पालयन्ति सर्वे छात्रशिक्षिका। प्रातःकाले वयम् ईश्वरं प्रार्थयामः। अध्ययनं कृत्वा वयं सर्वे क्रीडामः। सम्मानदानं सुज्ञानम् एषः उपदिशति। पठनेन सह अध्यात्मविद्याम् अस्मान् शिक्षयति। सच्चरित्रनिर्माणाय विद्यालयः अस्ति कीर्तिस्तम्भः। जीवनस्य लक्ष्यं प्रति उपदिशति एषः विद्यालयः। यथा श्री अरविन्दयोः दर्शनयुक्तः एषः विद्यालयः, तथा अन्यदर्शनयुक्तं प्रति अनुकरोति मम विद्यालयः। सर्वगुणसम्पन्न समभावसम्पन्न मम विद्यालयः। अत्र सन्ति कर्मचारी मित्रवत् मातृपितृवत् गुरवः। एतादृशः मम विद्यालयः मम कृते आशीर्वादः। वयम् आनन्देन पठामः, आनन्देन उपभोगं कुर्मः। नमामि मम विद्यालयं श्री अरविन्द विद्यालयः। स्वास्थ्यं भवतु, अग्रं गच्छतु इति मे वचनं। धन्यवादः।